श्रीगायत्री अष्टोत्तरशतनामावलिः ॐ श्रीगायत्र्ये नमः ॐ जगन्मात्रे नमः ॐ परब्रह्मस्वरूपिण्ये नमः ॐ परमार्थप्रदाय नमः ॐ जप्याय नमः ॐ ब्रह्मतेजोविवर्धिन्ये नमः ॐ ्रह्माश्ररूपिण्ये नमः ॐ भव्यायै नमः ॐ त्रिकालध्येयरूपिन्ये नमः ॐ त्रिमूर्तिरूपायै नमः ॐ सर्वज्ञायै नमः ॐ वेदमात्रे नमः ॐ मनोन्मन्ये नमः ॐ बालिकायै नमः ॐ तरुण्ये नमः ॐ वृद्धाय नमः ॐ सूर्यमण्डलवासिन्यै नमः ॐ मन्देहदानवध्वंसकारिण्ये नमः ॐ सर्वकारणाय नमः ॐ हंसारूढायै नमः ॐ वृषारूढायै नमः ॐ गरुडारोहिण्ये नमः ॐ शुभाये नमः ॐ षट्कुक्षे नमः ॐ त्रिपदायै नमः ॐ शुद्धायै नमः ॐ पञ्चशीर्षाये नमः ॐ त्रिलोचनाये नमः ॐ त्रिवेदरूपायै नमः ॐ त्रिविधायै नमः ॐ त्रिवर्गफलदायिन्ये नमः ॐ दशहस्तायै नमः ॐ चन्द्रवर्णाय नमः ॐ विश्वामित्रवरप्रदायै नमः ॐ दशायुधराय नमः ॐ नित्यायै नमः ॐ सन्तुष्टाय नमः ॐ ब्रह्मपूजिताय नमः ॐ आदिशक्ते नमः ॐ महाविद्यायै नमः ॐ शिशुम्नाख्याय नमः ॐ सरस्वत्यै नमः ॐ चतुर्विंशत्यक्षराढ्यायै नमः ॐ सावित्र्यय नमः ॐ सत्यवत्सलाय नमः ॐ सन्ध्याय नमः ॐ रात्र्यय नमः ॐ प्रभाताख्याय नमः ॐ साख्यनुकूलोद्भवायै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वविद्याय नमः ॐ सर्वमन्त्रादये नमः ॐ अव्ययाय नमः ॐ शुद्धवस्त्रायै नमः ॐ शुद्धविद्याय नमः ॐ शुक्लमाल्यानुलेपनाय नमः ॐ सुरसिन्धुसमायै नमः ॐ सौम्याय नमः ॐ ्रह्मलोकनिवासिन्यै नमः ॐ प्रणवप्रतिपाद्यार्थायै नमः ॐ प्रणतोद्धरणक्षमायै नमः ॐ जलाञ्जलिसुसन्तुष्टायै नमः ॐ जलगर्भायै नमः ॐ जलप्रियायै नमः ॐ स्वाहायै नमः ॐ स्वधाय नमः ॐ सुधासंस्थाय नमः ॐ स्रौषड्वषड्वषट्क्रियायै नमः ॐ सुरभ्ये नमः ॐ षोडसकलायै नमः ॐ मुनिबृन्दनिसेवितायै नमः ॐ यज्ञप्रियायै नमः यज्ञमूर्ते नमः ॐ सुक्सुवाज्यस्वरूपिण्यै नमः ॐ अक्षमालाधरायै नमः ॐ अक्षमालासंस्थायै नमः ॐ अक्षराकृत्यै नमः ॐ मधुछन्द नमः ॐ स्वच्छन्दायै नमः ॐ छन्दसाम्निधये नमः ॐ अङ्गुलीपर्वसंस्थानाय नमः ॐ चतुर्विंशतिमुद्रिकायै नमः ॐ ब्रह्ममूर्त्यै नमः ॐ रुद्रसिखायै नमः ॐ सहस्रपरमायै नमः ॐ अम्बिकायै नमः ॐ विष्णुहृद्गायै नमः ॐ अग्निमुख्यै नमः ॐ शतमध्याय नमः ॐ दशावय नमः ॐ सहस्रदलपद्मस्थाय नमः ॐ हंसरूपाये नमः ॐ निरञ्जनाय नमः चराचरस्थायै नमः ॐ चतुरायै नमः ॐ सूर्यकोटिसमप्रभायै नमः ॐ पञ्चवर्णमुख्यै नमः ॐ धात्रे नमः ॐ चन्द्रकोटिशुचिस्मिताय नमः ॐ महामायायै नमः ॐ विचित्राङ्ग्यै नमः ॐ मायाबीजनिवासिन्यै नमः ॐ सर्वयन्त्रात्मिकायै नमः ॐ सर्वतन्त्ररूपायै नमः ॐ जगद्दिताय नमः ॐ मर्यादापालिकायै नमः ओ मान्यायै नमः ॐ महामन्त्रफलप्रदायै नमः इति श्रीगायत्रीस्तोत्तरसतनामावळिः